सुहास्य वदना कन्ताटोपी च माला दण्डकमण्डलोदर कट्याङ्करक्षक त्रैगुण्यरहित त्रैलोक्यपालक विश्वनायक भक्तवत्सल कलियुगे श्री स्वामी समर्थ अवतार धारक पाहि मां ब्रह्मानन्दं परमसुखदं केवलं ज्ञानमूर्ति द्वन्द्वातीतं गगनसदृशं तत्त्वमस्यादिलक्ष्यम् एकं नित्यं विमलमचलं सर्वदी साक्षिभूतं भावातीतं त्रिगुणरहितं सद्गुरुं तं नमामि। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुर्साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। सद्गुरु स्वामी समर्थ महाराज देवताभ्यो नमः। आवाहनार्थे तुलसीपत्रं समर्पयामि। ॐ श्री सद्गुरु स्वामी समर्थ महाराज देवताभ्यो नमः। आसनार्थे तुलसीपत्रं समर्पयामि। ॐ श्री सद्गुरु स्वामी समर्थ महाराज देवताभ्यो नमः। घृतस्नानं समर्पयामि। घृतस्नानान्तरेण शुद्धोदकस्नानं समर्पयामि। सकल पूजार्थे सर्व उपचारार्थे गन्धपुष्पं समर्पयामि। शेष उपचारार्थे प्रार्थना पूर्वक नमस्कारं करोमि। ॐ मधुवात स्वरूपं गकार पूर्वरूपं मकारो मध्यमरूपम् अनुस्वारक्षान्तरूपं बिन्दुरुदरूपं नादसन्धानं सहिता सन्धि सैषा गणेश विद्या गणकरुचेन चोत् गायत्री छन्दा गणपति दैवता। ॐ गणपते नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्दशं पाचमं कुशधारिणं हृदं सवरदं यस्यैः प्राणं वचकदजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः भक्तानुकम्पिनं देवं जगत्कारणमुचदम् आविवृतं चतुर्यातो प्रकृते पुरुषात् परम् एवं दातनत्तं स योगी योगिनावरः। नमो व्रात्पदे नमो गणपते नमो ब्रह्मत्पदे नमस्यस्तु लम्बोदराय एकदन्ताय विघ्नाशने शिवसुताय श्रीवरदमूर्ते नमो नमः। श्री स्वामी समर्थ जय जय स्वामी समर्थ महाराज। श्री स्वामी समर्थ जय जय स्वामी समर्थ। श्री स्वामी समर्थ जय जय स्वामी समर्थ महाराज। श्री स्वामी समर्थ जय जय।